इयम् आकाशवाणी दिल्ली केन्द्रं संस्कृतसौरभम् इत्यस्मिन् कार्यक्रमे आधुनिकयुगे धर्मशास्त्रस्य उपयोगिता इति विषयम् आधृत्य अस्माभिः सह चर्चां कर्तुम् उपस्थिताः वर्तन्ते प्रोफेसर् भागीरथी नन्दवर्याः। अहमस्मि बी कामाक्षम्मा। आवयोः चर्चा आचार्य नमामि। नमो नमः। नमस्कारः। अद्यतन अस्माभिः चर्चनीयांशः वर्तते आधुनिकयुगे धर्मशास्त्रस्य प्रासङ्गिकता। तत्र वयं पश्यामः भगवद्गीतायां पुराणेषु इतिहासेषु विशिष्य भगवद्गीतायां वयं शृण्मः धर्मः इति शब्दः बहुत्र श्रूयते। उदाहरणार्थं कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मो विभवत्युत इत्यत्रापि धर्मशब्दः श्रूयते। पुनः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनुशुश्रुम इत्यत्रापि धर्मशब्दः श्रूयते। पुनः लोके रामो विग्रहवान् धर्मः इति सुप्रसिद्धं वाक्यं वर्तते। पुनः धर्मसंस्थापनार्थाय सम्भवामि युगे युगे इत्यपि गीतायां वर्तते। यदि विचारयामः अत्र धर्मशब्दः कर्तव्यकर्म इत्यस्मिन् अर्थे प्रयुक्तः वर्तते। अपि च काव्येषु मया दृष्टं वर्तते भूमिर्नद्यो भूधरा वा दिशो वा तिष्ठन्त्येते सर्वदा तुल्यरूपाः धर्मे भिन्ने भिन्नतां याति राष्ट्रं तस्मात् धर्मो नाम राष्ट्रस्य योनिः इत्यत्र धर्मशब्दः रिलिजियन् इत्यस्मिन् अर्थे प्रयुक्तः वर्तते। अपि च लोकव्यवहारे अपि धर्मशब्दः रिलिजियन् इत्यस्मिन् अर्थे दृश्यते। अपि च नीतिः इत्यस्मिन् अर्थे अपि धर्मशब्दः श्रूयते। अधुना प्रस्तुतसन्दर्भे धर्मशास्त्रम् इत्यत्र को नाम धर्मः, किं नाम शास्त्रं, किञ्चित् विवरणं यच्छन्तु कृपया। धन्यवादः महोदये। वस्तुतः भवत्या यद् उपस्थापितं तद् अत्यन्तं रमणीयं विद्यते। पश्यतु, धर्मः इति पदेन वयं बहुधा अर्थान् स्वीकुर्मः। क्वचित् धर्मः नाम कर्तव्यं कर्म, यथा ग्रन्थेषु विद्यमानानि पद्यानि आदाय भवत्या अत्र उदाहरणानि प्रस्तुतानि। रामः विग्रहवान् धर्मः इत्यत्र अपि धर्मशब्दः प्रयुक्तः वर्तते। किञ्च धर्मोऽपि क्वचित् क्वचित् लक्षणमिति अर्थं प्रस्तौति, यथा असाधारणधर्मो लक्षणम् इति। एवं भूताः अनेके अर्थाः धर्मपदाद् एव निःसृताः वर्तन्ते। यथा श्रीमद्भगवद्गीतायाम् उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः, किञ्च यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अपि च स्वधर्मे निधनं श्रेयः परधर्मो भयावहः इति अनेके एवं भूताः प्रयोगाः दृश्यन्ते, यत्र धर्मशब्दस्य एव योगः दृश्यते। तत्र वस्तुतः क्वचित् कौलं कर्म, क्वचित् जातिगतं कर्म, क्वचित् व्यावहारिकं कर्म, क्वचित् लाक्षणिकमपि कर्म इति एवं भूताः अनेके अर्थाः धर्मपदेन अत्र उपस्थिताः भवन्ति। वस्तुतः अस्मद्दृष्ट्या यदि वयं निरक्षरविवेकितया एतत् विचिन्तयामः तर्हि धर्मो नाम कर्म। भवती कुत्र कुत्रापि अन्विष्यतु नाम सर्वत्र धर्मपदेन कर्मार्थः एव उपतिष्ठते। तदेव स्वयं व्यासः गीतादिषु वदति, मनुस्मृतौ अपि मनुः वदति। एवं अस्माकं रामायणादि ग्रन्थेषु अपि एवं भूताः अर्थाः उपस्थिताः भवन्ति इति वयं सर्वे जानीमः। किन्तु आधुनिककाले धर्मशास्त्रस्य उपयोगिता इति श्रवणमात्रेण धर्मपदेन अत्र वयं धर्मपदेन विशिष्य स्मृतिं गच्छामः। का नाम स्मृतिः? धर्मशास्त्रापरपर्याया स्मृतिः। या स्मृतिः श्रुतिम् अनुगच्छति, श्रुतिं नाम वेदम् अनुगता स्मृतिः, सा एव स्मृतिः धर्मशास्त्रापरपर्याया। तदेव धर्मशास्त्रम् इदानीम् अस्माकं संस्कारेषु, अस्माकं न्यायालयेषु, अस्माकं दायभागादि कर्मसु, स्त्रीधनादिषु प्रत्यहम् अस्माकं जागतिकव्यवहारेष्वपि तद्धर्मशास्त्रम् अस्माभिः अङ्गीक्रियते, अनुस्रियते च। यथा तत्र को धर्मः इति जिज्ञासायां व्यासदेवः श्रीमन्महाभारते वदति, धारणात् धर्म इत्याहुः, धर्मो धारयते प्रजाः, यत्स्यात् धारण संयुक्तं
सधर्म इति निश्चयः। अत्यन्तं रमणीयमिदं पद्यं। धर्मः अस्मान् धारयति, वयमपि धर्मं धारयामः। यद् वयं धारयाम सोऽपि धर्मः। अतः भवती अत्यन्तं सूक्ष्मेक्षिकया इदं चिन्तयतु यत् धर्मः नाम अस्माकं कर्म, यत् करिष्यमाणं यत् क्रियमाणं उचितं कर्म, वेदविहितं कर्म, शास्त्रोक्तं कर्म, तादृशं कर्म एव धर्मः इति एतादृशः अर्थः अन्ते पर्यवस्यति। सोऽपि धर्मः तदपि कर्म अस्माकं सर्वत्र समाजे एव वर्तते इति नात्र संशयः। अत्यन्तम् उत्तम विचारः महोदय। धर्मः इति शब्देन कर्तव्य कर्म इति अस्य विचारस्य सारांशः इति। लोके एकं वाक्यं वर्तते, प्रयोजनम् अनुद्दिश्य मन्दोऽपि न प्रवर्तते। अर्थात् मूर्खः अपि प्रयोजनं विना न किञ्चित् कार्यं करोति। पुनः अनुबन्धचतुष्टये अपि अधिकारी, विषयः, सम्बन्धः, प्रयोजनं, तत्रापि प्रयोजनम् अवश्यं वर्तते। अतः अस्य धर्मशास्त्रस्य किं प्रयोजनम्? अत्यन्तं साधु प्रश्नः। प्रयोजनम् अनुद्दिश्य मन्दोऽपि न प्रवर्तते इति अस्माकं शास्त्रोक्तं वचनं। किमत्र धर्मस्य प्रयोजनं? पुरुषार्थचतुष्टयं नाम धर्मः, अर्थः, कामः, मोक्षः। यदि कश्चन अस्मान् पृच्छति किं तावदत्र प्रयोजनमिति, तर्हि वयं पुरुषार्थचतुष्टयं ब्रूमः, तत्रापि मोक्षमेव परमपुरुषार्थः इति वयं ब्रूमः। अस्माकं धर्मस्यापि अस्माकं धर्मशास्त्रस्यापि तादृशं प्रयोजनं। केन प्रकारेण? यदि धर्मशास्त्रम् अस्मान् उपदिशति एतत् करणीयम्, एतन्न करणीयम्, एवं करणीयम्, एवं न करणीयम्, अयं संस्कारः आचरणीयः, अयं संस्कारः एवम् आचरणीयः, एते संस्काराः वेदविहिततया एव अस्माभिः आचरणीयाः, तर्हि तत्र किं मुख्यं प्रयोजनं स्यात्? तत्र मुख्यं परमं प्रयोजनम् एव स्यात् मोक्षः। पुनः तत्र को नाम मोक्षः? भवती तु विदुषी अस्ति, भवत्येव जानाति यत् शाश्वतानन्द प्राप्तिः अति अद्वैत वेदान्त दृष्ट्या प्रोक्तमस्ति। धन्यवादः। तर्हि यदि आनन्दः एव मोक्षापरपर्यायः, परमानन्दः एव मोक्षापरपर्यायः, स एव मोक्षः अस्माकं कर्मभिः एव सिद्ध्यति। भवती साहित्यिका अस्ति, विश्वनाथः वदति काव्यप्रयोजन कथनावसरे, किंच काव्यात् धर्मप्राप्तिः भगवन्नारायण चरणारविन्दस्तवादिना। अर्थात् नारायणादि चरणारविन्दस्तवादिना अस्माकं धर्मप्राप्तिः भवति। तादृशमेव कर्म अस्माकं षोडश संस्कारेषु, अर्थात् जन्मनः आरभ्य मृत्युं यावत् प्रत्येकं मानवस्य जीवने क्रियमाणानि यानि कर्माणि, तेषु सर्वेषु कर्मसु वयम् एतादृशीम् उपासनामेव कुर्मः। यत्र देवाः उपास्यन्ते तत्र यानि स्तोत्राणि, ये स्तवादयः, तानि ते च सर्वमेव भगवन्तं प्रति गच्छति। भगवतः चरणयोः तादृशस्तवादि समर्पणेन यादृशः आनन्दः अस्माभिः तात्कालिकतया उपलभ्यते, स पारमार्थिकः, चिरन्तनः, शाश्वतः भवतु वा न वा इति अन्या कथा। परन्तु तात्कालिकतया यावत् कालावधि तादृशः व्यवहारः अस्माकं मनस्सु तिष्ठति, तदानीं जायमानः आनन्दः परमानन्दः इति वयं जानीमः। अतः परमानन्दप्राप्तिरेव धर्मस्य अथवा धर्माचरणस्य परमं प्रयोजनम् इति ब्रूमः। तत्र एतदपि अस्माकं शास्त्रेषु वर्तते, यदा वयं सर्वम् इतरं वस्तु विस्मरामः, पुनः मुख्यं यद् ध्येयं तदेव अनुसरामः, सर्वं विस्मृत्य मुख्यम् आनन्दं वयं यदा अनुसरामः, तदानीं तेनैव आनन्देन अस्माकं मोक्षापरपर्यायः आनन्दः स्वतः एव अस्माकं मनसि उद्रिक्तः भवति इति धर्ममाध्यमेन अस्माकं मोक्षप्राप्तिः आनन्दप्राप्तिः इति आनन्दप्राप्तिरेव परमं प्रयोजनं धर्मस्य। मन्ये एतदपेक्षया अपरं किमपि परमप्रयोजनं संसारे अन्यस्य कस्यचन वस्तुनः वर्तते। सत्यं महोदय, अस्मिन् प्रपञ्चे यः कोऽपि प्राणी आनन्दमेव अभिलषति। अतः प्रायः अस्माकं शास्त्रेषु, अस्माकं सर्वेषां शास्त्राणां परमं प्रयोजनं मोक्षः, अर्थात् परमानन्दप्राप्तिः। तद्वदेव धर्मशास्त्रस्यापि परमं प्रयोजनम् आनन्दः एव भवद्भिः प्रोक्तमस्ति। महोदय, पाश्चात्य
भावबाहुल्ये अस्मिन् समाजे धर्मशास्त्रस्य उपासनां वयं कर्तुं शक्नुमः वा? एतत् साध्यते वा? अयं कश्चन प्रश्नः रमणीयः, लोकानां कृते शिक्षणीयोऽपि। आदौ तावत् एतत् यत् धर्मशास्त्रमस्ति तस्य धर्मशास्त्रस्य किं स्वरूपं तत् चिन्तयामः, तस्य विचारं कुर्मः। अस्माकं शास्त्रेषु मनुः वदति, मनुस्मृतिः धर्मशास्त्रमादाय प्रकृष्टः ग्रन्थः। तत्र मनुः वदति एतस्य प्रश्नस्य उत्तरकाले वयं किञ्चित् धर्मशास्त्रं प्रति गच्छामः, अन्यथा अस्माकम् उत्तरस्य प्रासङ्गिकता नागच्छेत्। मनुः वदति को नाम धर्मः? अखिलः वेदः, वेदोऽखिलो धर्ममूलं, स्मृतिशीले च तद्विदाम्, आचारश्चैव साधूनाम्, आत्मनस्तुष्टिरेव च। भवती अवगच्छति? नाम वेदः एव धर्ममूलम्, अपरं च स्मृतिः, शीलम्, आचारः, पुनः आत्मनः तुष्टिः। एतानि सर्वाणि कर्माणि धर्ममूलान्येव वर्तन्ते। अतः अस्माकं तुष्टिः अपि धर्मबद्धा वर्तते। अपरं च को नाम वेदः? तत्र ग्रन्थकारः मनुः वक्ति श्रुतिस्तु वेदो विज्ञेयः, धर्मशास्त्रं तु वै स्मृतिः। अत्रैव अस्माकं बिन्दुः आयाति। धर्मशास्त्रम् एव स्मृतिः, स्मृतिर्नाम धर्मशास्त्रम्। धर्मशास्त्रं तत् कीदृशं? तत्रैव स वदति ते सर्वार्थेषु अभिमांस्ये ताभ्यां धर्मो हि निर्बभौ। एतेन किं सिद्ध्यति? न एतेन उपस्थिताः अर्थाः अमीमांस्याः भवन्ति, नाम तद्विषये वितर्कः न स्यात्। अस्माकं संस्कारेषु, अस्माकं कर्तव्येषु, अस्माकं कर्मसु यादृशः व्यवहारः आयाति, अथवा वेदप्रणिहिताः ये व्यवहाराः, ये संस्काराः, ये च मन्त्राः, ये समागताः, यादृशं कर्म यद् यत् समागच्छति तत् सर्वम् अवितर्क्यमेव, तद्विषये वितर्कः न स्यात्। किमर्थमित्युक्ते अस्माकं वेदः एव अप्रतर्क्यः, वेदविहितं कर्ममपि अप्रतर्क्यम्। अतः वेदविहितेन कर्मणा उपस्थितस्य धर्मशास्त्रस्य संस्कारानुसारितया धर्मशास्त्रमपि अप्रतर्क्यम्। केन प्रकारेण? यथा कुलधर्मं वयं चिन्तयामः, मम पितामहः एवं करोति स्म, एवं करणेन तस्य शान्तिप्राप्तिः भवति स्म, मम पितुः अपि शान्तिप्राप्तिः भवति स्म, तेन अस्माकं कौलिकधर्मस्य परम्परा अनुवर्तते स्म। एतेन मयापि तत् कौलिकं कर्म करणीयं, मयापि सः संस्कारः आचरणीयः। एतेन किं भवति? अस्माकं कश्चन निरन्तरः कार्यक्रमः सांस्कारिकः प्रचलति। तेन किं भवति? अस्माकं संस्कारः, अस्माकं दार्ढ्यम्, अस्माकं स्थिरत्वम्, अस्माकं समाजानुगुणत्वम्, अस्माकं समाजोपकारित्वम्, एतत् सर्वं तेनैव संस्कारेण, तेनैव धर्मेण सिद्ध्यति। यदा मनुष्यः किमर्थम् अहं जन्म गृहीतवान्, किमर्थं मम अस्यां धरायाम् उपस्थितिः, मया किं करणीयं, समाजस्य कृते मम किं कर्म, मया किम् उचितम् आचरणीयम् इति एतादृशं यदा चिन्तयति, तदनुगुणतया च व्यवहरति, ततः अपरः कोऽपि धर्मः नास्ति इति मम मतम्। एतेन अद्यावधि अस्माकं भारतवर्षस्य या परम्परा पूर्वस्मात् कालात् प्रचलिता अभूत्, सम्प्रत्यपि वर्तते। किम् उचितं, किम् अनुचितम् इति विचिन्त्य वयं कार्यं कुर्मः। रामादिवत् वर्तितव्यं न रावणादिवत् इति वयं एतादृशं वाक्यम् अनुसृत्य आचरामः इत्युक्ते एतस्य धर्मस्य अयं तावत् प्रभावः। अतः धर्मः नाम कर्मविशेषः, तस्य कर्मणः स्वीकारेण, तस्य कर्मणः आचरणेन अस्माकं पाश्चात्यपृष्ठभूमिः, पाश्चात्यानुकरणं स्वतः एव पराभूतं भविष्यति इत्यत्र नास्ति संशयः। आगच्छतु पाश्चात्यपरम्परा, आगच्छतु पाश्चात्यप्रभावः, परन्तु यावत् अस्माकं जातिगतं कर्म, कौलिकं कर्म वयम् अनुसरामः, तदा अस्माकं पाश्चात्यप्रभावेण न किमपि क्षत्स्यति इति मम मतिः। धन्यवादः आचार्य। अधुना संस्कृतसौरभम् इत्यस्य अन्तर्गते आधुनिकयुगे धर्मशास्त्रस्य उपयोगिता इति विषयमधिकृत्य प्रोफेसर् भागीरथ नन्दवर्यैः सह चर्चासत्रं सम्पन्नम्।